हरिः ॐ। वाचस्पतिं विश्वकर्माणमूतये मनोयुजं वाजे हत्याहुवेम स नो येदिष्ठा हवनानि जोषते विश्वशम्भोरवसे साधुकर्मा। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्तापि चाकशीः यामिषं गिरिशन्तहस्तेऽभिभष्यस्तवे शिवाङ्गिरित्रतां कुर्माहि गोषीः पुरुषं जगते शिवेन वचसा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असते अध्यवोचदधिवत्ता प्रथमो दैव्योऽभिषके अहेगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुण उत भभ्रः सुमङ्गलः ये क्षेमागो रुद्राभितो दिक्षुश्रिताः सहस्रशो वैशाखो एडहीमहे असत्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदिशन्नदिशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे अथ ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः भ्रमं च धन्वनस्तमुभयोराग्नियोज्या याश्च ते हस्त इषभः पराता भगवो वप भवदत्य धनस्त्वगो सहस्राक्षसतेषु धे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्जन्धनः कपर्दिनो विशल्यो मानवागो हुता अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतुर्मीधुष्टम अस्ते बभूवते धनुः तयास्मान् विश्वदस्त्वमयक्ष्मया परिद्भुज नमस्ते अस्त्वायुधायानादताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणद्दु विश्वतः अथो य इषभिस्तवारे अस्मन्निदेहितम् नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्रुषाय दिव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानान् पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ददामिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय
गणानां पतये नमो नमो रोहिताय स्थपतये भिक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय जयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आप्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रियाभिभ्यो जिघागोषभ्यो मुष्टदां पतये नमो नमो सीमभ्यो नभ्यञ्चरभ्यः प्रकृन्तानां पतये नमो नम उष्टीशिने गिरिशराय कुलञ्चानां पतये नमो नम इषुमभ्यो दन्वाभिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्याभ्यश्च वो नमो नम आसेनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावभ्यश्च वो नमो नमः सपाभ्यश्च पापदिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपदिभ्यश्च वो नमः नमः व्याधिभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगोहतेभ्यश्च वो नमो नमो भित्सेभ्यो भित्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्गृहीतेभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगजभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीजुष्टमाय रेषुमते च नमो क्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीघ्राय च नम ऊर्व्याय च वस्वन्याय च नमः श्रोतस्याय च क्लीव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च भगल्
नमो जघन्याय च बुद्ध्रियाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसाम्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेनाय आशुरताय च नमः शूराय चावभिन्दते च नमो वर्मिने च वरुथिने च नमो भिर्मिने च कवचिने च नमः श्रुताय च शुरसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमचे च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सृत्याय च पथ्याय च नमः खाद्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैषम्याय च नमः कूत्याय च वत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्याय च रेष्ट्रियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कोल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लात्याय च नमः षष्ट्याय च फेन्याय च नमः श्रीगत्याय च प्रभात्याय च नमः हिरण्याय च प्रपथ्याय च नमः किकोशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृप्याय च नमः स्थल्प्याय च केक्याय च नमः काट्याय च गह्वरेष्टाय च नमो क्रतय्याय च निवेष्टाय च नमः पाकोसत्याय च रजस्याय च नमः शुष्क्याय च हरिप्याय च नमो लोप्याय चोलप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशक्त्याय च नमो पगुरमानाय च भिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्यरिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वक्केभ्यो नमः निर्हतेभ्यो नमः आमीवक्केभ्यः द्रापे अन्धसस्मथे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मोमो येषां किञ्चनाममते या ते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृणजीवसे इमागो रुद्राय तपसे कवर्तिने क्षयप्तीराय प्रभरामहे मतिम् यथा नः समशद्धिपते चतुष्पथे विश्वं पुष्टं ग्रामे अस्मिन्ननादुरम् मृणानो रुद्रोतनोमयस्कृधि क्षयत्तीराय नमसा विधेमते
उक्षन्तमुतमान उक्षितम् मानावधीर्पितरं मातमातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो कोशमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आराप्ते गोघ्न उत पुरुषग्ने क्षयद्वीराय सुन्नमस्ते ते अस्तु रक्षा च नो अति च देव प्रोक्यथा च नश्चर्म यच्छक्तिपर्हाः स्तुतिश्रुताङ्गद्दशदैयुवानं मृगन्न भीममुपहस्तमुग्रम् विराजरित्रे रुद्रस्तवानो अन्यं ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणस्य परित्येषस्य दुर्मतिरघायोः अवस्थिरामघवभ्यस्तनुष्वमीत्वस्तोकायतनयाय मृडय मेढष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृप्तिं वसान आचर पिनाकं बिभ्रतागहे गिरिधविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रको हेतयोऽन्यमस्मन्निव पञ्चुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुकाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या येषागो सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिखण्डाः सर्वादः क्षमाचराः नीलग्रीवाश्चितिखण्डादिवगो रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयो विशिखाशक्कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनाले ये पथां पथिरक्षय ऐलभृतायभ्युधः ये दीप्तानि प्रचरन्ति श्रुकावन्तो निषङ्गिनः य एतावन्तश्च भूयाकोशश्च दिशो रुद्रावितस्थिरे तेषाको सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेशीर्दशोदिशीर्दशोत्तस्तेभ्यो नमस्ते न मृडयन्तु तेजं निष्मायश्च नोत्ते स्थितं भोजं भेदधामि त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतादे यो रुद्रो अग्नो यो अप्सुयो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै
रुद्र